लीलया कुचेलमौनिपालितं कृपाकरं नीलनीलमिन्द्रनीलनीलकान्तिमोहनं बालनीलचारुकोमलालकं विलासगोपाल बालजारचोरबालकृष्णमाश्रये। इन्दुकुन्दमन्दहासमिन्दिराधराधरं नन्दगोपनन्दनं सनन्दनादिवन्दितं नन्दगोदनं सुरारिमर्दनं समस्तगोपालबालजारचोरबालकृष्णमाश्रये। वारिहारहीरचारुकीर्तितं विराजितं द्वारकाविहारमम्बुजारिसूर्यलोचनं भूरिमेरुधीरमादिकारणं सुसेव्य गोपालबालजारचोरबालकृष्णमाश्रये। शेषभोगसायिनं विशेषभूषणोज्ज्वलं घोषमानकिङ्किणी विभीषणादिपोषणं शोषणाकृताम्बुधिं विभीषणार्चितं पदं गोपालबालजारचोरबालकृष्णमाश्रये। पण्डिताखिलस्तुतं पुण्डरीकपाश्वरं कुण्डलं प्रभासमानतुण्डगण्डमण्डलं पुण्डरीकसन्नुतं जगन्नुतं मनोज्ञकं गोपालबालजारचोरबालकृष्णमाश्रये। आञ्जनेयमुख्यपालवानरेन्द्रकृन्दनं कुञ्जरारिभञ्जनं निरञ्जनं सुभाकरं मञ्जुकञ्जपत्रनेत्रराजितं विराजितं गोपालबालजारचोरबालकृष्णमाश्रये। रामणीययज्ञधाम भामिनी वरप्रदं मनोहरं गुणाभिराम उन्नतोन्नतं गुरुं सामगानवेणुनादलोलमज्जितास्तकं गोपालबालजारचोरबालकृष्णमाश्रये। रङ्गदिन्दिराङ्गमङ्गलाङ्गशौर्यवासदा सङ्गदासुरोत्तमाङ्गभङ्गकप्रदायकं तुङ्गवैरवाभिराममङ्गलामृतं सदा गोपालबालजारचोरबालकृष्णमाश्रये। बालकृष्णपुण्यनामलालितं सुभाष्टकं ये पठन्ति सात्विकोत्तमा सदा मुदाच्युतं राजमानपुत्रसम्पदादिशोभनानि ते साधयन्ति विष्णुलोकमव्ययं न राश्यते। इति बालकृष्णाष्टकम्।